ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदनाल्गव अध्यायं गुणत्रयविभागयोगम् एडवश्लोकमु रजोरागात्मकं विद्धि संगसमुद्भवम् ఓ అర్జున రజోగుణము మోహావేశ ప్రవృత్తితో కూడినది అది ప్రాపంచిక కోరికలు మరియు మమకారముల వల్ల జనిస్తుంది మరియు ఆత్మను కామ్యకర్మల పట్ల ఆసక్తిచే బంధించి వేస్తుంది रजो रजो रागात्मकं रागात्मकं विद्धि विद्धि रजो रागात्मकं विद्धि रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तृष्णासङ्गसमुद्भवम् ङ्गसमुद्भवम् तृष्णा सङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णा रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति तन्नि बध्नाति कौन्तेय कौन्तेय तन्नि बध्नाति कौन्तेय तन्नि बध्नाति कौन्तेय कर्मसङ्गेन कर्मसङ्गेन देहिनं देहिनम् कर्मसङ्गेन देहिनम् कर्मसङ्गेन देहिनम््नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रजो गात्मकं रागात्मकं विद्धि विद्धि रजो रागात्मकं विद्धि रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तृष्णासङ्गसमुद्भवम् ङ्गसमुद्भवम् तृष्णा सङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति तन्नि बध्नाति कौन्तेय कौन्तेय तन्नि बध्नाति कौन्तेय तन्नि बध्नाति कौन्तेय कर्मसङ्गेन कर्मसङ्गेन देहिनं देहिनम् कर्मसङ्गेन देहिनम् कर्मसङ्गेन देहिनम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि रजो रागात्मकं विद्धि तृष्णा तृष्णासङ्गसमुद्भवम् तन्नि बध्नातिकौन्तेय तन्नि कौन्तेय कर्मसङ्गेन देहिनम् कर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धि रजोरागात्मकं विद्धि तृष्णासङ्गद्भवम् तृष्णासङ्गसमुद्भवम् तन्नि बध्नाति कौन्तेय तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् कर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्नि कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि कौन्तेय कर्मसङ्गेन देहिनं तन्नि कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि कौन्तेय कर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि कौन्तेय कर्मसङ्गेन देहिनम् तन्नि कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकम् विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्नि बध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कर्म कौन्तेयकर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् न्नि बध्नाति कौन्तेय न देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कौन्तेय बध्नाति न देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेयकर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कौन्तेय कर्म कौन्तेयकर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कौन्तेय कर्म कौन्तेयकर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धितृष्णासङ्गसमुद्भवं तन्नि बध्नातिकौ तेय कर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धितृष्णासङ्गसमुद्भवं तन्नि कर्म तेयकर्मसङ्गेन देहिनम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कर्म कर्मसङ्गेन देहिनं सर्वं श्रीकृष्णर्पणमस्तु